कान्ताय कल्याणगुणैकधाम्ने नवद्युनाथप्रतिमप्रभाय नारायणायाखिलकारणाय श्रीप्राणनाथाय नमस्करोमि। अनाकुलं गोकुलमुल्ललास यत्पालितं नित्यमनाविलात्मा तस्मै नमो नीरदनीलभासे कृष्णाय कृष्णारमणप्रियाय। अपि त्रिलोक्या बहिरुल्लसन्ति तमोहरन्ति मुहुरान्तरं च दिश्यादृशं नो विशदां जयन्ति मध्वस्य कीर्तिर्दिननाथदीप्तिम् तमोनुदानन्दमवापलोकः तत्त्वप्रदीपाकृतिगोगणेन यदास्य शीतांशुभुवा गुरूंस्तान् त्रिविक्रमार्यान् प्रणमामि वर्यान्। मुकुन्दभक्त्यै गुरुभक्तिजायै सतां प्रसत्यै च निरन्तरायै गरीयसीं विश्वगुरोर्विशुद्धां वक्ष्यामि वायोरवतारलीलाम्। तां मन्त्रवर्णैरनुवर्णनीयां शर्वेन्द्रपूर्वैरपि वक्तुकामे संक्षिप्नुवाक्ये मयि मन्दबुद्धौ सन्तो गुणाढ्याः करुणां क्रियासुः। उच्चावचायेन समस्तचेष्टाः किं तत्र चित्रं चरितं निवेद्यम् किन्तूत्तमश्लोकशिखामणीनां मनोविशुद्ध्यै चरितानुवादः। मालाकृतस्तच्चरिताख्यरत्नैः असूक्ष्मदृष्टेः सकुतूहलस्य पूर्वापरीकारमथापरं वा क्षाम्यन्तु मे हन्तमुहुर्महान्तः। श्रीवल्लभाज्ञां ससुरेन्द्रयाञ्चां सम्भाव्यतमां त्रिलोक्यां प्राणेश्वरः प्राणिगणप्रणेता गुरुः सतां केसरिणो गृहेभूत्। ये ये गुणा नाम जगत्प्रसिद्धाः यं तेषु स्म निदर्शयन्ति साक्षान्महाभागवतप्रबर्हं श्रीमन्तमेनं हनुमन्तमाहुः। कर्माणि कुर्वन् परमाद्भुतानि सभासु दैवीषु सभाजितानि सुग्रीवमित्रं स जगत्पवित्रं रमापतिं रामतनुं ददर्श। पादारविन्दप्रणतो हरीन्द्रः तदा महाभक्तिभराभिनुन्नः। अग्राहि पद्मोदरसुन्दराभ्यां दोर्भ्यां पुराणेन स पूरुषेण अदार्यसालावलिदारणेन व्यापादितेन्द्रप्रभवेन तेन प्राद्योतनिप्रीतिकृतानि कामं मधुद्विषासन्दिदिशे स वीरः। कर्णान्तमानीय गुणग्रहीत्रा रामेण मुक्तो रणकोविदेन स्फुरन्नसौ वैरिभयङ्करोऽभूत् सत्पक्षपाती प्रदरो यथाग्र्यः। गोभिः समानन्दितरूपसीतः स्ववह्निर्दग्धपलाशिराशिः। अहो हनूमन्नववारिदोऽसौ तीर्णाम्बुधिर्विष्णुपदेन नाम। अपक्षपाती पुरुषस्त्रिलोक्याम् अभोगभोक्तापतगाधिराजम् विश्वम्भरं बिभ्रदसौ जिगाय त्वरापराक्रान्तिषु चित्रमेतत्। निबध्यसेतुं रघुवंशकेतु भ्रूभङ्गसम्भ्रान्तपयोधिमध्ये मुष्टिप्रहारं दशकाय सीता सन्तर्जनाग्र्योत्तरमेष कोदात्।
जाज्वल्यमानोज्ज्वलराघवाग्नौ चक्रे स सुग्रीवसूयायजूके आध्वर्यवं युद्धमखे प्रतिप्रस्थात्रा सुमित्रातनयेन साकम् रामार्चनेयो नयतः प्रसूनम् द्वाभ्यां कराभ्यामभवत्प्रयत्नः एकेन दोष्णा नयतो गिरीन्द्रम् सञ्जीवनाद्याश्रयमस्य नाभूत् सदारितारिं परमं पुमांसं समन्वयासीन्नरदेवपुत्र्या वह्निप्रवेशाधिगतात्मशुद्ध्या विराजितं काञ्चनमालयेव श्यामं स्मितास्यं पृथुदीर्घहस्तं सरोजनेत्रं गजराजयात्रम् वपुर्जगन्मङ्गलमेष दृग्भ्यां चिरादयोध्याधिपतेः सिषेवे राज्याभिषेके वसितेऽत्र सीता प्रेष्ठायनस्तां भजतां दिशेति रामस्य वाण्या मणिमञ्जुमाला व्याजेन दीर्घां करुणां बबन्ध हृदोरुसौहार्द्रभृताधिमौलिन्यस्तेन हस्तेन दयार्द्रदृष्ट्या सेवाप्रसन्नोऽमृतकल्पवाचा दिदेशदेवः सह भोगमस्मै प्रेष्ठो न रामस्य बभूव तस्मात् न रामराज्ये सुलभं च किञ्चित् तत्पादसेवारतिरेष नैच्छत् तथापि भोगान्ननु सा विरक्तिः नमो नमो नाथ नमो नमस्ते नमो नमो राम नमो नमस्ते पुनः पुनस्ते चरणारविन्दम् नमामि नाथेति नमन्सरे मे किं वर्णयामः परमं प्रसादम् सीतापतेस्तत्र हरिप्रबर्हे मुञ्चन्महीं नित्यनिषेवणार्थम् स्वात्मानमेवैष ददौ यदस्मै स्वानन्दहेतौ भजतां जनानां मग्नः सदा रामकथासुधायाम् असाविदानीं च निषेवमाणः रामं पतिं किं पुरुषे किलास्ते तस्यैव वायोरवतारमेनम् सन्तो द्वितीयं प्रवदन्ति भीमम् स्पृष्टैव यं प्रीतिमतानिलेन नरेन्द्रकान्ता सुषुवेत्र कुन्ती इन्द्रायुधं हीन्द्रकराभिनुन्नम् चिच्छेदपक्षान् क्षितिधारिणां प्राक् बिभेदभूभृद्वपुरङ्गसङ्गात् चित्रं सपन्नो जननीकराग्रात् पुरे कुमारानलसान् विहारान् निरीक्ष्य सर्वानपि मन्दलीलः कैशोरलीलां हतसिंहसङ्घां वने प्रवृत्तां स्मरति स्म सूत्कः भुक्तं च जीर्णं परिपन्थि दत्तं विषं विषण्णो विषभृद्गणोतः प्रमाणकोटेः सहि हेलयागात् नेदं जगज्जीवनदेत्र चित्रम् दग्ध्वा पुरं योगबलात् स निर्यन् धर्मानि वस्वान् सहजान् दधानः अदारिभावेन जगत्सु पूज्यः योगीव नारायणमाससाद समर्प्य कृत्यानि कृतीकृतानि व्यासाय भूम्ने सुकृतानि तावत् करिष्यमाणानि च तस्य पूजाम् सङ्कल्पयामास स शुद्धबुद्धिः विष्णोः पदश्रिद्बकसन्निरासी क्षिप्तान्यपक्षिप्रकरः सुपक्षः ससोदरोऽथादितराजहंसः स राजहंसीमिव राजकन्याम्
इन्दीवरश्रीजयसुन्दराभम् स्मेराननेन्दुम् दयितं मुकुन्दम् स्वमातुलेयं कमलायताक्षम् समभ्यनन्दत्सुचिराय भीमः महागदं चण्डरणं पृथिव्याम् बार्हद्रथं मंक्षुनिरस्य वीरः राजानमत्युज्ज्वलराजसूयम् चकार गोविन्दसुरेन्द्रजाभ्याम् दुःशासनेनाकुलितान् प्रियायाः सूक्ष्मानरालानसितांश्च केशान् जिघांसया वैरिजनस्य तीक्ष्णः स कृष्णसर्पानिव सञ्चिकाय जाज्वल्यमानस्य वने वनेलम् दिधक्षतः पार्थिवसार्थमुग्रम् सत्त्वानि पुंसाम् भयदानि नाशम् वृकोदराग्नेर्गुरुतेजसापुः भोगाधिका भोगवतोरुणाक्षान् इतस्ततः सञ्चलतो धरेन्द्रे बहून् द्विजिह्वान् मणिमत्पुरोगान् असौ कटून् क्रोधवशान् जघान अथैष वेषान्तरभस्मलीनः क्रमेण वायुप्रभवः सुतेजाः रुद्धाखिलाशं मुखरं प्रचण्डम् भस्मीचकाराखिलकीचकौघम् स कृष्णवर्त्मा विजयेन युक्तः मुहुर्महाहेतिधरो प्रधृष्यः भीष्मद्विजाद्यैरतिभीषणाभम् विपक्षकक्षं क्षपयन् विरेजे तरस्विनः प्रोच्चलितानधीरान् निर्दग्धपक्षानतितीक्ष्णकोपान् सधार्तराष्ट्रान् बहुहेतिलीलः विनाश्य विश्वान् परयाश्रियाभात् कृष्णाङ्घ्रिपङ्केरुहभृङ्गराजः कृष्णामुखाम्भोरुहहंसराजः प्रजासरोजावलिरश्मिराजः ससोदरो राजतवीरराजः पौत्रे पवित्राह्वयजामि पौत्रे धरां निधायासुरधीषु तापम् कीर्तिं त्रिलोक्यां हृदये मुकुन्दम् भेजे पदं स्वं सहजैः स भीमः विष्णोः पदान्तं भजतानिलेन घोरप्रघातैरिति नाशितास्ते रसोज्झिताश्चञ्चलवृत्तयोलम् शोभां न भेजुः सुरवैरिमेघाः एतत्प्रतीपं किल कर्तुकामाः नष्टौजसः सङ्कटमेवमाप्य मुकुन्दवैगुण्यकथां स्वयोग्याम् काले कलावा कलयन्ततेलम् यो भूरिवैरोमणिमान्मृतः प्राक् वाग्मी बुभूषुः परितोषितेशः सशङ्कराख्योऽङ्घ्रितलेषु जग्ने स्पृधा परेऽप्यासुरिहासुरेन्द्राः सान्नाय्यमव्यक्तहृदाखुभुग्वा श्वावा पुरोडाशमसारकामः मणिस्रजं वा प्लवगो व्यवस्थः जग्राह वेदादिकमेष पापः जनो न मेन्नापरथेति मत्वा षठश्चतुर्थाश्रममेष भेजे पद्माकरं वा कलुषीचिकीर्षुः सुदुर्दमो दुष्टगजो विशुद्धम् अवैदिकं माध्यमिकं निरस्तम् निरीक्ष्य तत्पक्षसुपक्षपाती तमेव पक्षं प्रतिपादुकोऽसौ न्यरूरुपन्मार्गमिहानुरूपम् असत्पदे संसदसद्विविक्तम् मायाख्यया संवृतिमभ्यधत्त ब्रह्माप्यखण्डं बत शून्यसिद्ध्यै प्रच्छन्न बौद्धोऽयमतः प्रसिद्धः यद्ब्रह्मसूत्रोत्करभास्करं च प्रकाशयन्तं सकलं स्वगोभिः
अचोचुरद्वेदसमोहवाहम् ततो महातस्करमेनमाहुः स्वसूत्रजातस्य विरुद्धभाषी तद्भाष्यकारोऽहमिति ब्रुवन्यः तं तत्क्षणाद्यो न दिधक्षति स्म सव्यासरूपो भगवान् क्षमाब्धिः निगमसन्मणिदीपगणो भवत्तदुर्वाग्गणपङ्कनिगूढभाः अविदुषामिति सङ्करताकरः स किल सङ्कर इत्यभिशुश्रुवे विश्वं मिथ्या विभुरगुणवानात्मनां नास्ति भेदः दैत्या इत्थं व्यदधत गिरां दिक्षु भूयः प्रसिद्धिम् आनन्दाद्यैर्गुरुगुणगणैः पूरितो वासुदेवः मन्दं मन्दं मनसि च सतां हन्त नूनं तिरोभूत् इति श्रीमत्कविकुलतिलकश्रीत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्यविरचिते श्रीमत्सुमध्वविजये महाकाव्ये आनन्दाङ्के प्रथमः सर्गः।